श्रीमहाकालभैरवकवचं श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वरं। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः सम्यक् किमथो कथयाम्यहं। महाकालमहं वन्दे सर्वसिद्धिप्रदायकं देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगंबरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान् मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशि देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं। पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद्देवी विघ्ननाशो यथा भवेत् सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे। पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत्। श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः। कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते। दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके
यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः। वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता। इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे। आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वद दयाधार साधकाभीष्टसिद्धये। कृपां कुरु जगन्नाथ वद वेदविदां वर। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः साम्यक् किमथो कथयाम्यहम्। महाकालमहं वन्दे सर्वसिद्धिप्रदायकम् देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात्। सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता। कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः। विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः। अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले। कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान्। मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा। तस्य नाम तु देवेशि देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा। कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा। वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारवपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं। पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः। इति ते कथितं तुभ्यं देवानामपि दुर्लभम्। अनेन पठनाद्देवी विघ्ननाशो यथा भवेत्। सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः। महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे। पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत्।
श्रद्धा श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वरं। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः साम्यक् किमथो कथयाम्यहं महाकालमहं वन्दे सर्वसिद्धिप्रदायकं देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगंबरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान् मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशि देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारवपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभं
अनेन पठनाद्देवी विघ्ननाशो यथा भवेत्। सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः। महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे। पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत्। श्रद्धा श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते। बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः। कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते। दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः। वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता। इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे। आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं। तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वर। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः साम्यक् किमथो कथयाम्यहम्। महाकालमहं वन्दे सर्वसिद्धिप्रदायकं देवदानवगन्धर्व किन्नर परिसेवितं। कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात्। सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता। कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः। विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः। अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले। कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान्। मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः। गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशि देवा गायन्ति भावुकाः। शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः। राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं
महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारवपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद्देवी विघ्ननाशो यथा भवेत् सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत् श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वर। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः सम्यक् किमथो कथयाम्यहं महाकालमहं वन्दे सर्वसिद्धिप्रदायकं देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान् मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः
गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशी देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारवपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद्देवी विघ्ननाशो यथा भवेत् सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत् श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वर। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः सम्यक् किमथो कथयाम्यहं महाकालमहं वन्दे सर्वसिद्धिप्रदायकं देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते।
प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले कूर्चद्वन्द्वं महाकालं प्रसीदेते पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान् मन्त्रग्रहणमात्रेण भवेत सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशि देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद्देवी विघ्ननाशो यथा भवेत् सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत् श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वर। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः साम्यक् किमथो कथयाम्यहं महाकालमहं वन्दे सर्वसिद्धिप्रदायकं देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता कालिका साधने चैव विनियोगः प्रकीर्तितः
ॐ श्मशानस्थो महारुद्रो महाकालो दिगंबरः कपालकर्त्रिका वामे शूलं खट्वांगं दक्षिणे भुजंगभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले कूर्चद्वन्द्वं महाकालं प्रसीदेते पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान् मन्त्रग्रहणमात्रेण भवेत सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशि देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद्देवी विघ्ननाशो यथा भवेत् सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद्वा प्रयत्नेन सदानन्दमयो भवेत् श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनाद्देवी भवे नित्यं महाकविः कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वरं। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः साम्यक् किमथो कथयाम्यहं महाकालमहं वन्दे सर्वसिद्धिप्रदायकं देवदानवगन्धर्वं किन्नरपरिसेवितं
कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता। कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः। विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः। अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले। कूर्चद्वन्द्वं महाकालं प्रसीदेते पदद्वयं लज्जायुग्मं वह्निजाया सतो राजेश्वरो महान्। मन्त्रग्रहणमात्रेण भवेत् सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशी देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः। राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं। पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम्। अनेन पठनाद्देवी विघ्ननाशो यथा भवेत् सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः। महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे। पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत्। श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते। बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनाद्देवी भवे नित्यं महाकविः। कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते। दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः। वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता। इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे। आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु
काली त्रैलोक्यमोहन तनमे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वर। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः साम्यक् किमथो कथयाम्यहम् महाकालमहं वन्दे सर्वसिद्धिप्रदायकम् देवदानवगन्धर्व किन्नरपरिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात् सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान् मन्त्रग्रहणमात्रेण भवेत सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशि देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद् देवी विघ्ननाशो यथा भवेत् सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत् श्रद्धा श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीं
श्रद्धया श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता। इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे। आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये कृपां कुरु जगन्नाथ वद वेदविदां वर। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः सम्यक् किमथो कथयाम्यहम्। महाकालमहं वन्दे सर्वसिद्धिप्रदायकम् देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात्। सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता। कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः। विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः। अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले। कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान्। मन्त्रग्रहणमात्रेण भवेत सत्यं महाकविः गद्यपद्यमयी वाणी गंगा निर्झरिता तथा। तस्य नाम तु देवेशि देवा गायन्ति भावुकाः शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा। कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा। वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं। पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः। इति ते कथितं तुभ्यं देवानामपि दुर्लभम्। अनेन पठनाद्देवी विघ्ननाशो यथा भवेत्। सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः वैरिमध्ये विशेषतः। महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे। पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद्वा प्रयत्नेन सदानन्दमयो भवेत्। श्रद्धा श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते। बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत्
त्रिसन्ध्यं पठनाद्देवी भवे नित्यं महाकविः। कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते। दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः। वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता। इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे। आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति। श्रीदेव्युवाच देवदेव महाबाहो भक्तानां सुखवर्धनं केन सिद्धिं ददात्याशु काली त्रैलोक्यमोहनं तन्मे वददयाधार साधकाभीष्टसिद्धये। कृपां कुरु जगन्नाथ वद वेदविदां वरं। श्रीभैरव उवाच गोपनीयं प्रयत्नेन तत्त्वात् तत्त्वं परात्परम् एष सिद्धिकरः सम्यक् किमथो कथयाम्यहम्। महाकालमहं वन्दे सर्वसिद्धिप्रदायकम् देवदानवगन्धर्व किन्नर परिसेवितं कवचं तत्त्वदेवस्य पठनात् घोरदर्शने सत्यं भवति सान्निध्यं कवचस्तवनान्तरात्। सिद्धिं ददाति सा तुष्टा कृत्वा कवचमुत्तमं साम्राज्यत्वं प्रियं दत्त्वा पुत्रवत् परिपालयेत्। कवचस्य ऋषिर्देवी कालिका दक्षिणा तथा विराट् छन्दः सुविज्ञेयं महाकालस्तु देवता। कालिका साधने चैव विनियोगः प्रकीर्तितः। ॐ श्मशानस्थो महारुद्रो महाकालो दिगम्बरः कपालकर्त्रिका वामे शूलं खट्वाङ्गं दक्षिणे भुजङ्गभूषिते देवी भस्मास्थिमणिमण्डितः ज्वलत्पावकमध्यस्थो भस्मशय्या व्यवस्थितः। विपरीतरतां तत्र कालिकां हृदयोपरि पेयं खाद्यं च चोष्यं च तौ कृत्वा तु परस्परम् एवं भक्त्या यजेद्देवं सर्वसिद्धिः प्रजायते। प्रणवं पूर्वमुच्चार्य महाकालाय तत्पदं नमः पातु महामन्त्रः सर्वशास्त्रार्थपारगः। अष्टाक्षरो महामन्त्रः सर्वाशापरिपूरकः सर्वपापक्षयं याति ग्रहणे भक्तवत्सले। कूर्चद्वन्द्वं महाकालं प्रसीदेति पदद्वयं लज्जायुग्मं वह्निजाया सतुराजेश्वरो महान्। मन्त्रग्रहणमात्रेण भवेत सत्यं महाकविः। गद्यपद्यमयी वाणी गंगा निर्झरिता तथा तस्य नाम तु देवेशि देवा गायन्ति भावुकाः। शक्तिबीजद्वयं दत्त्वा कूर्चं स्यात् तदनन्तरं महाकालपदं दत्त्वा मायाबीजयुगं तथा कूर्चमेकं समुद्धृत्य महामन्त्रो दशाक्षरः। राजस्थाने दुर्गमे च पातु मां सर्वतो मुदा वेदादिबीजमादाय भगवान् तदनन्तरं महाकालाय सम्प्रोच्य कूर्चं दत्त्वा च पठद्वयं ह्रीङ्कारपूर्वमुद्धृत्य वेदादिस्तदनन्तरं महाकालस्यान्तभागे स्वाहान्तमनुत्तमं धनं पुत्रं सदा पातु बन्धुदारानिकेतनं। पिङ्गलाक्षो मञ्जुयुद्धे युद्धे नित्यं जयप्रदः सम्भाव्यः सर्वदुष्टघ्नः पातु स्वस्थानवल्लभः। इति ते कथितं तुभ्यं देवानामपि दुर्लभम् अनेन पठनाद्देवी विघ्ननाशो यथा भवेत्। सम्पूजकः शुचिस्नातः भक्तियुक्तः समाहितः सर्वव्याधिविनिर्मुक्तः
वैरिमध्ये विशेषतः महाभीमः सदा पातु सर्वस्थानवल्लभं काली पार्श्वस्थितो देवः सर्वदा पातु मे मुखे पठनात् कालिका देवी पठेत् कवचमुत्तमं शृणुयाद् वा प्रयत्नेन सदानन्दमयो भवेत् श्रद्धा श्रद्धया वापि पठनात् कवचस्य यत् सर्वसिद्धिमवाप्नोति यद्यन्मनसि वर्तते बिल्वमूले पठेद्यस्तु पठनात् कवचस्य यत् त्रिसन्ध्यं पठनात् देवी भवे नित्यं महाकविः कुमारीं पूजयित्वा तु यः पठेद् भावतत्परः न किञ्चित् दुर्लभं तस्य दिवि वा भुवि मोदते दुर्भिक्षे राजपीडायां ग्रामे वा वैरिमध्यके यत्र यत्र भयं प्राप्तः सर्वत्र प्रपठेन्नरः तत्र तत्राभयं तस्य भवत्येव न संशयः वामपार्श्वे समानीय शोभितां वरकामिनीं श्रद्धया श्रद्धया वापि पठनात् कवचस्य तु प्रयत्नतः पठेद्यस्तु तस्य सिद्धिः करे स्थिता इदं कवचमज्ञात्वा कालं यो भजते नरः नैव सिद्धिर्भवेत् तस्य विघ्नस्तस्य पदे पदे आदौ वर्म पठित्वा तु तस्य सिद्धिर्भविष्यति।